श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षोडशं दशकं नरनारायणावतारवर्णनं तक्षयागवर्णनं च। तक्षो विरिञ्चतनयोधमनोस्तनूजा लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ततौ पितृसु स्वधाञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। मूर्तिर्हि धर्मगृहिणी सुसुवे भवन्तं नारायणं नरसघं महितानुभावम्। यज्जन्मनि प्रमुदितः कृततूर्यघोषाः पुष्पोत्करान् प्रबवृषु नुनुवुः सुरौघाः। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपःसमराभिलव्यैः पर्याय निर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम्। अन्वाचरनुपतिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् पदरिकाश्रम मध्यवात्सीः। शक्रोधते शमतपोफलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारम्। कामो वसन्तमलया नीलबन्धुशाली कान्ता कटाक्ष विशिखे विकसद्विलासैः। विध्यन्मुहुर्मुहुरकम्बमुदीक्ष्य सत्त्वां भीतस्त्वयाध जगते मृदुहासभाजा। भीत्यालमङ्गज वसन्तसुराङ्गनावः मन्मानसन्दिहजुषुध्वमिति ब्रुवाणः। तौ विस्मयेन परितस्तुवतामथैषां प्रादर्शयस्व परिचारककातराक्षीः। सम्मोहनाय मिलिता मदनादयस्ते त्वत्तासिका परिमलैः किल मुहमापुः। तत्तां त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम्। दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन्महिमामर्षात्। एवं प्रशान्तरमणीयतरावतारात् तत्तोऽधिको वरद कृष्णतनुस्त्वमेव। तक्षस्तु धातुरतिलालन तक्षस्तु धातुरतिलालनया रजोऽन्धः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत्। येन व्यरुन्ध स भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुताव्यमानीत्। क्रुद्धेशमर्तितमगः कृतशीर्षः देवप्रसादितहरार्तद् लब्धजीवः। त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं तक्षयागवर्णनं चेति षोडशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तदशं दशकं ध्रुवचरितवर्णनम्। उत्तानपादनृपतेर्मनुनन्दनस्य छाया बभूव सुरुचिर्नितरामभीष्टा। अन्या सुनीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगतिः शरणं गताभूत्। अङ्गे पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीति सुतोधिरोक्ष्यन्। आचिक्षिपे किल शिशुः सुतरां सुरुच्या
दुस्सन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं तृप्तिनिकितसकतो निजाम्बाम् सापि स्वकर्म गतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवेशशंस आकर्ण्यसोऽपि भवतर्चननिश्चितात्मा माने निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदित मन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्णहृदयेन नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्धितेन निन्ये घटोरतपसा किल पञ्चमासान् तावत्तपोफलनिर्च्छसिते दिगन्ते देवार्थितस्त्वमुदयत्करुणाद्रचेताः त्वत्रूपचित्रसनिलीनमदेः पुरस्तात् आविर्बभूविध विभो गरुडाधिरूढः त्वत्दर्शनप्रमदभारतरङ्गितन्तं तृभ्यान् निमग्नमिव रूपरसायनेते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टना वानसि दरेण तथा दरेण तावत् विबोध विमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीय भावम् राज्यञ्चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्यूचिषि त्वयि कते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः तते कते च वनमादृतराज्यभारः यक्षेण देव निगते पुनरुत्तमेऽस्मिन् यक्षैश्च युद्धनिरतो विरतो मनुक्त्या शन्त्या प्रसन्नहृदयात् धनतादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन्ध्रुवपदे मुदितो तोयमास्ते एवं स्वभृत्य जनपाललोलधीस्त्वं पातालयाधिपनिरुन्धि ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टादशं दशकं पृथुचरितवर्णनं जातस्य ध्रुवकुलन् एव तुङ्गकीर्तेः अङ्गस्य व्यजनीसुतस्य वेननामा तत्तोषव्यधितमदिस्य राजवर्यः त्वत्पादे निकितमनावनङ्गतोऽभूत् पापोपीक्षिति तलपालनाय वेनः पौराध्यैरुपनिकितः कठोरवीर्यः सर्वेभ्यो निजफलमेव सम्प्रशंसन् भूचक्रे तव यजना नियन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दोर्दण्डात् दोर्दण्डे परिमथिते त्वमा विरासीः विख्यातः पृथुरिति तापसो
पतिष्ठैः सूतात्यैः परिणुत भावि भूरि वीर्यः वेनार्त्या कपलित वेनार्त्या कपलित तसंपदन् धरित्रीम् आक्रान्ता निज धनुषा समामकार्षीः भूयस्तान् निज कुलमुख्यवत्सयुक्तैः देवात्यैः समुचित चारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदहस्त्वम् आत्मानै यजति मघैस्त्वयि त्रिधामन् आरब्धे शततम वाजिमेधयागे स्पर्धालुशतमघ एत्यनीचवेषः कृत्वाश्वन् तव तनयात् पराजितोऽभूत् देवेन्द्रन् मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डल जुहूषौ रुद्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वं तद्दत्त्वौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहन् हितानि शंसन् चैक्षिष्ठाः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं ददानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वादगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम 18 दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ 19विंशतितमं दशकं प्राचेतसकथानुवर्णनम्। पृथोस्तु लप्ता पृथुधर्मकर्मढः प्राचीनवर्गेर्युवतौ शतत्रुतौ प्रच्छेदसो नाम सुचेत सत्सुतान् आजीजनत्वत्करुणाकुरानिव पितुःशुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरता तशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन् तदृशुर्मनोहरम् तथा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शना धृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशत् भक्ततमस्तवस्तवम् स्तवञ्चबन्तस्तममे जलान्तरे भवन्तमासे विशतायुधं समाग भवत्सुखा स्वादरसादमीष्वियान् बभूव कालो ध्रुववन् शीघ्रता तपोभिरेषा मतिमात्रवर्तिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयादनारत प्रदर्शितात्मा भवतात्मताययौ कृपाबलेनैव पुरप्रचेतसां प्रकाशमागाः पदकेन्द्र वाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्जिततुदिः प्रचेदसां तावतया च तामपि त्वमेव कारुण्यभरात्वरा नदाः भवद्विचिन्ताभिशिवाय देहिना भवत्वसौ रुद्रनुदिश्च कामदा अवाप्य कान्तान् तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तक्षणा च मां प्रयास्यथेदिन्यगतो मुदैवतान्
ततश्च ते भूतलरुधि नस्तरून् क्रुद्धा दहन्तो दृहिणेन वारिताः द्रुमश्च तत्तान् तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षञ्च सुतं कृताध्वराः प्रच्छेदसो नारदलब्धया धिया अवापुरानन्दपदं तथा विदः त्वमेष वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम 19विंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ 20तमं दशकं ऋषभयोगीश्वरचरितवर्णनम्। प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेयराजातिथितो हि नाभिः त्वां दृष्टवानिष्टतमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्थ्यमाणः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायामधमेरुदेव्यां त्वमंशतो भूऋषभाभिधानः प्रभाविता शेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सकमेरुदेव्या तपोवनं प्राप्य भवन्निषेवी कतः किलानन्दपतन् पतन्ते इन्द्रस्त्वदुःखर्षकृतातमरुषात् ववर्षनास्मिन् न जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन व्यदधासु वर्षम् जितेन्द्र तत्तान् कमनीं जयन्तीम् अधोत्वहन्नात्मरताशयोऽपि अजीजनस्तत्र सुदन्तनोजान् येषां क्षितीशो भरतोऽग्रजन्मा नवाभवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोफलात् भूसुरभूयमीयुः उक्त्वा सुतेभ्यो मुनीन्द्रमध्ये वृत्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अथा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्य मानः विकारहीनो विचचार कृत्स्नां महीमहिनात्मरसाभिलीनः क्षयव्रदङ्गो मृगकाकचर्यां चिरञ्चरन्नाप्य परं स्वरूपं तवाकृताङ्गः कुडकाचले त्वं तापान् ममापाकुरुवादनाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम 20तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ 21तमं दशकं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम्। मध्योद्भवे भुवयिला वृद्धनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुदिभिः समुपास्यमानं सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् भद्राश्वनामकैलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणोयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देव हयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्य पुरुषैः
परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिमेकसुज्ञानप्रदन् नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनिकेतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानं तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्ये हुतीचि खलु रम्यकणाम्नि वर्षे तत्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलं मत्सर कृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हृण्मय समाह्वयमौतराहम् आसीनमत्रिधृतिकर्मढ कामढाङ्गम् संसेवते पितृगणप्रवरोऽयमायम् तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः तंष्टाग्रगृष्ट घनभृष्ट करिष्ठवर्ष्मा त्वं पाहि विघ्नयुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतकण्ठमुख्यैः त्वं साङ्ख्ययोगनिधिभिः समुपास्यमानः आकल्पकालमिक साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् प्लाक्षेरुकरूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामणिवह्निरूपम् क्रौञ्चेम्पुरूपमथ वायुमयं च शाखे त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्व भयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्याशुरुन्धि नरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरकथा गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम् अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपदान् गृहाश्रमी गुरोर्गिरा काननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलां स्वतःप्रशान्तोऽपि तथा कृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः तथो भवन्नाम युते सुतेरतिम् समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भियाम् पुरा मनाक् त्वत्स्मृतिवासना बलात् जुहाव नारायण नामकं सुतम् दुराशयस्यापि तथा त्वन्निर्गतत्वदीयनामाक्षर मात्रवैभवात् पुरोभिपेतुर्भवदीय पार्षदाः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्भाष्य विकर्षतो भटान् विमुञ्चतेत्या रुरुधुर्पलादमी
निवारितास्ते च भवज्जलैस्तदा तदीय पापन्निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भूदण्ड नमस्ते पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यः विकिता व्रतादयः पुनन्ति पापन् ननुनन्ति वासनाम् अनन्तसेवात् निकृण्णति त्वयि इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदगृहीणाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नरनाम बुद्ध्याभिमुकुन्द कीर्तनं तहत्य गौघान् महिमास्य तादृशः यथाग्निः रेधांसि यथौषधं गतान् इति प्रभो तत्पुरुषा बभाषिरे इतीरितैर्याम्य पटैरपाश्रुते भवत्पठानाञ्च कने तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं पिरापि भवत्पठेरसौ स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिरे भक्तेष्ण गम्यतामिति स्वकीयभृत्या न शिक्षतुच्छकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्याननाम द्वाविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतुपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः तत्सेवनौ व्यधितसर्गविवृधिकामः आविर्बभूविथ तदा लसतक्षपाहुः तस्मै वरन्दति दत्ताञ्च वधूमसिग्नीं तस्यात्मजास्तव युतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्तु वृषिरनुग्रहमेव मेने भक्तोत्तमस्तु वृषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिसृजतः कुलौघान् दौहित्रसूनु रथतस्य च विश्वरूपः तत्स्तोत्रवर्मितमजा वयदिन्द्रमाजौ देवत्वदीय महिमा खलु सर्वचैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही निरुपतिरङ्गिरसप्रभावात् सप्त्वैक पुत्रमध तत्र हते सपत्नी सङ्घैरमुख्य दवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्शनविधो निरुपतिन्ययुङ्क्त स्तोत्रञ्च मन्त्रमपि नारदोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सखि सप्तरात्रे लब्ध्वाप्यकुण्ठमदिरन्व भजत् भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धकणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरधसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्कापयन् गुणगणन् तव सुन्दरीभिः
कंकातिरेकरहितो ललितञ्चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स्वरूप्य गिरिमाप्य महत् समाजे निःशङ्कमङ्गकृतवल्लभमङ्गचारिं तं शङ्करं परिहसन्नुमयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरभिभ्रममपास्य कतः पदन्ते तत्सेवनेन दिदिरेन्द्रवधोत्यर्थापि तान् प्रत्युतेन्द्र सुकृतो मरुतोऽभिलेभे तुष्टाशयेऽपि शुभतैव भवन्युषेवा तत्तादृशस्त्वमव मां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतुभक्त्यानं चेति त्रयोविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन् नमस्ते। नारायणाखिलगुरो भगवन् नमस्ते।